रुचिरकम्पितकुण्डलमण्डलसुचिरमीशननर्तितपन्नगे अमरताडिदुन्दुभिसुन्दरं वियति गायति दैवतयौवते नमति यद्यदमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतं परिमतन् पदपङ्करुहाचिरं व्यहरताः करतालमनोहरं त्वदवभग्नविभुग्नफणागणे गलितशोणितशोणितपातसी पणिपतावसीदति सन्नतास्तदबलास्तव माधवपादयोः अयि पुरैव चिराय परिसृत त्वदनुभावविलीनहृदोहिताः मुनिभिरप्यनवाप्यपतैस्तवैर्नुनुवुरीश भवन्तमयन्त्रितं फणिवधूजनभक्तिविलोकन प्रविकसत्करुणाकुलचेतसा पणिपतिर्भवताच्युतजीवितस्त्वयि समर्पितमूर्तिरवानमत् रमणकं व्रजवारिधिमध्यगं पणिरिपुर्न करोति विरोधिताम् इति भवद्वचनान्यतिमानयन् पणिपतिर्निरगाधुरगैः समं फणिवधूजनदत्तमणिव्रजज्वलितहारदुकूलविभूषितः तटगदैः प्रमदाश्रुविमिश्रितैः समगतास्वदनैर्दिवसावधौ निशिपुनस्तमसा व्रजमन्दिरं व्रजितुमक्षम एव जनोत्करे स्वपति तत्र भवच्चरणाश्रये दवकृशानुररुन्धसमन्ततः प्रबुदितानत पालय पालयेत्युदयदार्थ रवान् पशुपालकान् अवितुमाशुपपातमहानलं किमिह चित्रमयं खलु ते मुखं शिखिनिवर्णत एव हि पीतता परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो हरहरे दुरितैः सह मे गदान् श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द आनन्दचिन्मयने शरणं श्रीचोट्टानिकर भगवती अम्मये शरणं नारायण अखिलगुरोर्भगवन् नमस्ते।